வணக்கம். ஸ்ரீமன் நாராயணீயம் தசகம் 61. ததச்ச பிருந்தாவனதோதிதூரதோ வனம் கதஸ்த்வம் கலு கோபகோகுலைः ஹிருதந்தரே பக்ததரத்விஜாங்கனா கதம்பகானுக்ரகநாக்ரகம் வகன் ததோ நிரீக்ஷ்யா शरणे वनान्तरे किशोरलोकं क्षुदिदं तृषाकुलम् अतूरतो यज्ञपरान् द्विजान् प्रति व्यसर्जयोतीति वियाचनायतान् कदेष्वतो देष्वपिदायदे पितां कुमारकेष्वोदनयाचिषु प्रभो शुरुस्थिरा अभ्यभिनिन्युरश्रितिं न किञ्चिदूषूञ्च महीसुरोत्तमाः अनादरात् किन्नदियोऽकि बालकाः समाययोर्युक्तमिदं हि यज्वसु चिरादभक्ताः खलु ते महीश्वराः कथं हि भक्तं त्वयि तैः समर्प्यते। निवेदयत्वं गृहिणी जनाय मां दिशेयुरत्नं करुणाकुलायिमाः इति स्मितात्रं भवतेरितागताः ते तारकातारजनं ययाचिरे। गृहीतनाम्नि त्वयि सम्प्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः चिरं धृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुत्ता अभिदूर्णमाययुः। विलोलपिञ्चं चिकुरे कबोलयोः समुल्लसत्कुण्डलमात्रमीषिते निताय बाहुं सुकृतं ससीमणि स्थितं भवन्तं समलोकयन्तताः। तदा च काचिद्वधुभागमोद्यता गृहीतहस्तादयिदेन यज्वना तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेशकैवल्यमहो कृतिन्यसौ आताय भोज्यान् अनुगृह्यता पुनः द्वदङ्गसङ्गस्पृगयोजदीर्घृहं विलोक्य यज्ञाय विसर्जयन्निमाः चगर्तपत्रूनभितास्वगर्हणात् निरूप्य दोषं निजमङ्कनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वैस्त्वमभिष्टुतो द्विजैः मरुत्पुरादी च निरुन्ति मेघतान्। नारायणाखिल गुरो भगवन् नमस्ते। श्रीहरये नमः।